भवतां सर्वेषां संस्कृत ईपीजी पाठशालायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणम् अध्यापयन्नस्मि। अधुना पाठेऽस्मिन् व्याकरणस्य शब्दानुशासनस्य अस्य प्रयोजनानि यानि इतोपि सन्ति तानि अधिकृत्य अत्र अहं प्रतिपादयितुम् इच्छामि। गते पाठे शब्दानुशासनस्य प्रयोजनानि कानि इति प्रश्ने रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति समाधानेन व्याकरणाध्ययनस्य प्रवर्तकफलयोः विषये प्रतिपादितम्। तदुत्तरं पुनः शब्दानुशासनस्य अस्य भूयः प्रयोजनानि वर्तन्ते इति भाष्यकारेण प्रतिपाद्यते। इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इति अष्टौ प्रयोजनानि अधिकृत्य अष्टौ आनुषङ्गिकप्रयोजनानि अधिकृत्य इदानीं पाठे अस्मिन् प्रतिपाद्यते मया। व्याकरणाध्ययनस्य रक्षोहागमलघ्वसन्देहान् विहाय अन्यान्यपि प्रयोजनानि सन्ति। तानि कानि? तदाह भाष्ये इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि ते सुराः दुष्टशब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति यो वा इमां चत्वारि उतत्वः सक्तुमिव सारस्वतीं दशम्यां पुत्रस्य सुदेवोऽसि वरुण इति इमानि त्रयोदश प्रयोजनानि आनुषङ्गिकानि भवन्ति। रक्षोहादीनां प्रयोजनानाम् एतेभ्यः प्रयोजनेभ्यः पूर्वं कथनं तेषां प्राधान्यबोधनाय तेषां रक्षोहागमलघ्वसन्देहानां प्राधान्यात् तेषां कथनम् आदौ उक्तं। तेषां प्रधानत्वं च वाक्यार्थावगमहेतुक पदपदार्थज्ञानाधीनत्वेन अन्तरङ्गत्वात् तेषां प्राधान्यम्। अतः अन्तरङ्गत्वात् तेषाम् आदौ प्रतिपादनं कृतं। ततः परं वक्ष्यमाणानां प्रयोजनानां तु शब्दापशब्दप्रयोगविधिनिषेधविषयत्वेन बहिरङ्गत्वेन एतेषां वक्ष्यमाणानां प्रयोजनानां बहिरङ्गत्वमिति कारणात् इमानि प्रयोजनानि अनन्तरं प्रतिपादितानि तेभ्यः रक्षोहागमलघ्वसन्देहेभ्यः प्रयोजनेभ्यः अनन्तरम्। अतः अत्र प्रयोजनानि इति शब्दस्य प्रवर्तकानि फलानि इत्यर्थः, अर्थात् व्याकरणाध्ययन प्रवर्तकफलानि इति तात्पर्यम्। तत्र वक्ष्यमाणानि वाक्यानि प्रवर्तकानि तद्बोध्यानि फलानि इति विवेकः। अर्थात् यानि प्रयोजनानि इति कथ्यन्ते तानि सर्वाण्यपि व्याकरणाध्ययनं प्रवर्तकत्वेन वर्तन्ते। तर्हि तद्वारा फलस्य प्राप्तिर्भवति, प्रत्यवायपरिहारो वा मोक्षप्राप्तिर्वा इत्येवं रीत्या फलानि लभ्यन्ते तथा आचरणेन। अतः एतेषाम् आनुषङ्गिकत्वात् पूर्वोक्तेभ्यः प्रयोजनेभ्यः पृथग् उपादानं, न तु रक्षोहादिभिः सह एतेषां कथनं नास्ति इति अत्र भिन्नभिन्नतया द्वयोः प्रयोजनयोः अर्थात् मुख्यप्रयोजनात् आनुषङ्गिकप्रयोजनानां पृथक् कथने तात्पर्यम्। इत ऊर्ध्वम् इमानि आनुषङ्गिकप्रयोजनानि अत्र प्रतिपाद्यन्ते। अत्र पाठे अष्टौ प्रयोजनानि अधिकृत्य प्रतिपाद्यते मया। इतः उत्तरत्र पाठे अवशिष्टानि प्रयोजनानि अधिकृत्य च प्रतिपाद्यते। तत्र प्रथमं प्रयोजनं तावत् ते सुराः इति। अत्र भाष्यवचनमस्ति ते सुराः। ते सुराः हेलयो हेलयः कुर्वन्तः परा बभूवुः तस्मात् ब्राह्मणेन न म्लेच्छितवै नापभाषितवै म्लेच्छो हवा एष यदपशब्दः म्लेच्छो मा भूम इत्यध्येयं व्याकरणम् इति वर्तते। अत्र ते असुराः हेलयः हेलयः इति अपशब्दं प्रयुज्य पराबभूवुः पराजयं प्राप्तवन्तः। अतः ब्राह्मणेन न म्लेच्छितवै म्लेच्छाः मा भूम न म्लेच्छितवै इत्यत्र म्लेच्छा मा भूम अपभाषणेन अपशब्दप्रयोगेन म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम्। अत्र कः अपशब्दः वर्तते, कः अपशब्दः तैः असुरैः प्रयुक्तः इति प्रश्ने तत्र समाधानमुच्यते। अत्र हेलय शब्दे कः दोषः इति प्रश्ने केचन इत्थं वदन्ति,
हेलयः इत्यत्र हैहे प्रयोगे हैहयोः इति सूत्रेण हे शब्दस्य टेः प्लुते प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावेन भाव्यं। हे असुराः हे अरयः इत्यत्र प्रकृतिभावेन भाव्यं। यतः हैहे प्रयोगे इति सूत्रेण हे है अनयोः शब्दयोः प्लुतविधानात् प्लुतात् परत्र यदा अच् परत्र भवति तदा प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावो भवति। तर्हि अत्र प्रकृतिभावेन भाव्यमासीत्, परन्तु हेलयः हेलयः इति पूर्वरूपं कृत्वा एङः पदान्तादति इति सूत्रेण पूर्वरूपं कृत्वा हेलयः हेलयः इति असुरैः प्रयुक्तं। तर्हि अतः हेलयः इत्यत्र हैहे प्रयोगे हैहयोः प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण च प्लुतप्रकृतिभावयोः अकरणं दोषः। अतः अयं दोषः वर्तते, अयम् अपशब्दः वर्तते। अत्र एतादृश अपशब्दप्रयोगेन ते पराजिताः इति कथयति इदं वाक्यं। ततः परम् अत्र अस्मिन् शब्दे वस्तुतः त्रयः दोषाः अभिधीयन्ते। प्रथमः दोषस्तावत् हे शब्दस्य प्लुतः तत्प्रयुक्तप्रकृतिभावश्च भवेत्, परन्तु तत्र प्लुतप्रकृतिभावयोः अकरणम् अत्र शब्दे दोषः इति प्रतिपादितं। हेलयः इत्यस्मिन् शब्दे द्वितीयदोषं प्रति अनुधावनं वर्तते। हेलयशब्दे द्वितीयदोषः कः? हेलयः इत्यत्र पदद्वित्वे कर्तव्ये वाक्यस्य द्वित्वं कृतं। हे अलयः अलयः इति वक्तव्ये हे अलयः हेलयः इति वाक्यस्यैव द्वित्वं कृतं। स च दोषः इति केचन अभिप्रयन्ति। सर्वस्य द्वे इति सूत्रेण द्वित्वं विधीयते। तेन सूत्रेण पदस्यैव द्वित्वं विधीयते, न तु वाक्यस्य। अतः हेलयः हेलयः इति वाक्यस्त्वद्वित्वकरणात् अयं कश्चन दोषः इति केषाञ्चन अभिप्रायः। अतः एतादृश अपशब्दप्रयोगात् वाक्यद्वित्वं करणात् एतादृश अपशब्दप्रयोगेन ते असुराः पराभूवुः इति कथनस्य तात्पर्यम्। अतः वयमपि असुरसदृशाः म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इति तात्पर्यम्। व्याकरणाध्ययनेन पदस्यैव द्वित्वं भवति, न तु वाक्यस्य इति ज्ञानस्य सत्वात् एतादृश अपशब्दप्रयोगस्य प्रसक्तिर्नास्ति। अतः व्याकरणस्य अध्ययनं कर्तव्यम्। अन्यथा व्याकरणाध्ययनं विना अपशब्दप्रयोगद्वारा म्लेच्छत्वम् अस्मासु च स्यात् इति कथनस्य तात्पर्यम्। एवं द्वितीयदोषम् अभिधाय तृतीयदोषमप्यत्र अस्मिन् शब्दे अभिधत्ते ग्रन्थकारः। का आवश्यकता तृतीयदोषस्य कथनाय? तर्हि द्वितीयदोषेऽपि किञ्चित् अस्वारस्यं वर्तते। द्वितीयः यः दोषः उद्भावितः पदस्य द्वित्वे कर्तव्ये वाक्यस्य द्वित्वं कृतमिति तदपि न युक्तं। नेदं द्वित्वम् अपि तु ऐच्छिकः द्विप्रयोगः अयम् इति कथ्यते। इदं तु द्वित्वमेव न, अपि तु ऐच्छिकः पुनः प्रयोगः इति। एवं सति अत्र द्वित्वस्यैव अप्रसक्त्या द्वित्वमेव नास्ति इति यदा उच्यते तदानीं न कश्चित् दोषस्य सद्भावः अत्र। तर्हि कः दोषः वक्तव्यः अस्मिन् शब्दे येन अपशब्दप्रयोगेन ते असुराः पराभूताः म्लेच्छाः सञ्जाताः इति चेत् हे अरयः इति वक्तव्ये हेलयः इति लत्वप्रयोगः दोषः इति बोध्यम्। अतः न म्लेच्छितवै इत्यस्य न अपभाषितवै इत्यर्थः। म्लेच्छो वै अपशब्दः इत्युक्तम्। एवं च हेलयः इति लकारयुक्त अपशब्दप्रयोगेन ते असुराः म्लेच्छाः सञ्जाताः। अपशब्दं प्रयुञ्जते ते असुराः, अतः म्लेच्छः नाम अपशब्दः। तत्कथं म्लेच्छो नाम पुरुषविशेषः वा देशविशेषो वा। एवं सति म्लेच्छशब्देन कथम् अपशब्दः उच्यते इति चेत् निन्दार्थक म्लेच्छ धातोः कर्मणि घञ् प्रत्ययो भवति, तेन म्लेच्छा विषयः इत्यर्थः। तर्हि म्लेच्छा विषयत्वम् अपशब्दे वर्तते इति कारणात् म्लेच्छः इति शब्दस्य अपशब्दः इत्यर्थः। म्लेच्छनं नाम निन्दा। निन्दा च शास्त्रबोधित विपरीतोच्चारणेन पापसाधनत्वात् अत्र अपशब्दप्रयोगस्य म्लेच्छनं वर्तते। एवं च म्लेच्छा नाम निन्द्याः इत्यर्थः। अतः म्लेच्छाः निन्द्याः मा भूम इत्यध्येयं व्याकरणम् इति तात्पर्यम्। एवं च असुरसदृशाः म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इति सिद्धम्। एवं च इदमपि किं साक्षात् व्याकरणाध्ययनस्य प्रयोजनं न, अपि तु व्याकरणाध्ययनप्रवर्तकतया व्याकरणाध्ययने प्रवर्तते, येन अत्र पापभाक्त्वम् अस्मासु यथा न स्यात्। अतः अस्य आनुषङ्गिकत्वप्रयोजनं सिद्धम्। एवमेव अन्येषामपि प्रयोजनानां व्याकरणाध्ययनप्रवर्तकत्वं तद्वारा पापनिवृत्तिर्वा उत पुण्यलब्धिर्वा फलमिति ज्ञातव्यम्। ततः परं द्वितीयं प्रयोजनं दुष्टः शब्दः। अत्र भाष्यवचनं वर्तते दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्याप्रयुक्तो न तमर्थमाह स वाग्वज्रः यजमानं हिनस्ति यतेन्द्र शत्रुस्वरतोपराधात् इति। अत्र स्वरवर्णशब्दयोः सर्वनामत्वाभावात् ताभ्यां तसि प्रत्ययः कथम् इति प्रश्नः अत्र
वर्तते। अत्र स वाग्वज्रः यजमानं हिनस्ति यतेन्द्रशत्रुः स्वरतोपराधात् स्वरतः अपराधात् इति प्रयोगः अत्र भाष्यवचने वर्तते। स्वरतः स्वरशब्दात् तसि प्रत्ययः कृतः, सर्वनाम्नः विधीयते तसि प्रत्ययः। तर्हि स्वरशब्दस्य सर्वादिगणे कुत्रापि अप्रवेशात् अस्य सर्वनामसंज्ञायाश्च असत्वात् कथमस्मात् तसि प्रत्ययः इति प्रश्नः। तर्हि तस्य समाधानम् उच्यते आद्यादिगणपठितत्वात् आभ्यां शब्दाभ्याम् अत्र तसि प्रत्ययः बोध्यः। दुष्टः शब्दः स्वरतो वर्णतो वा इति, स्वरतः वर्णतः उभयत्रापि तसि प्रत्ययः अनयोः शब्दयोः आद्यादिगणपठितत्वात्। यथा वा आदितः इत्युच्यते अन्ततः इत्युच्यते, तद्वत् स्वरतः वर्णतः इति स्वरशब्द वर्णशब्दयोः आद्यादिगणे पठितत्वात् आभ्यामपि शब्दाभ्यां तसि प्रत्ययः सिद्ध्यति। एतदुत्तरम् अस्य भाष्यवचनस्य अर्थः निरूप्यते। यदर्थप्रतिपादनाय प्रयुक्तः शब्दः स्वरवर्णदोषेण यदि अनभिमतम् अर्थं यदि कथयति तदा सा वाक् एव वज्रायुधः सन् यजमानं हिनस्ति हन्ति। यथा इन्द्रशत्रुशब्दः स्वरदोषात् यजमानं हिंसितवान् इत्यर्थः। स्वरवर्णदोषेण प्रयुक्तः शब्दः न केवलम् अनभिमतार्थबोधकः अपितु प्रत्यवायोत्पादनद्वारा हिंसकश्च भवति। एतदेव वाग्वज्रशब्देन अत्र प्रतिपाद्यते। यथा अध्वर्युकृतात् होमात् यजमाने धर्मोत्पत्तिः, तथा तत्कृत अपशब्द प्रयोगजन्य पापात् यजमाने प्रत्यवायश्च जायते इति तात्पर्यम्। तद्वदेव सा वाक् वज्रायुधः भूत्वा यजमानं हिनस्ति इति तात्पर्यम्। तत्र उदाहरणमपि प्रदर्शयति। यथा इन्द्रशत्रुः नाम इन्द्रशत्रुशब्दः, यतेन्द्रशत्रुः स्वरतोपराधात् इत्यत्र इन्द्रशत्रुशब्दः स्वरेण अपराधः तत्र जातः, अतः सः यजमानं हिंसितवान् हिनस्ति। तद्वदेव अस्मासु अपि स्यात् इति तात्पर्यम्। तत्र वृत्रासुरः इन्द्रस्य नाशाय कश्चन यागम् आरब्धवान्, आभिचारयागम् आरब्धवान्। तत्र इन्द्रशत्रुर्वर्धस्व इति मन्त्रः ऊहितः। तत्र शत्रुशब्दः यः रिपौ रूढः सः अत्र न स्वीक्रियते, अपितु शमयिता शातयिता इत्यर्थे यौगिकः क्रियावाचकः शब्दः, क्रियाप्रवृत्तिनिमित्तकः शब्दः अत्र स्वीक्रियते। शत्रुशब्दः शद् धातोः ण्यन्तात् औणादिक कृन् प्रत्यये कृते निष्पद्यते इति बोध्यम्। तेन अत्र शत्रुशब्दस्य यौगिकत्वात् बहुव्रीहि तत्पुरुषयोः अर्थे भेदः सिद्ध्यति। इन्द्रस्य शत्रुः इन्द्रशत्रुः, इन्द्रः शत्रुः यस्य सः इन्द्रशत्रुः इति अत्र बहुव्रीहि समासे तत्पुरुष समासे च रूपसाम्येपि अर्थे भेदः वर्तते। तत्पुरुषे कृते इन्द्रशत्रुः इत्यस्य इन्द्रस्य शातयिता भव इत्यर्थः सिद्ध्यति। इन्द्रशत्रुः वर्धस्व, इन्द्रस्य शत्रुः वर्धस्व इत्यर्थः, इन्द्रस्य शातयिता वर्धस्व इत्यर्थः लभ्यते। बहुव्रीहौ आश्रिते सति इन्द्रः शातयिता यस्य सः इन्द्रशत्रुः, इन्द्रशत्रुः शः वर्धस्व, इन्द्रः शातयिता यस्य सः वर्धस्व इत्यर्थः लभ्यते। तथा सति यस्तावत् यागं कुरुते तस्य इन्द्रः शातयिता भवति इति तात्पर्यम्। अत्र अध्वर्युना तत्पुरुषमाश्रित्य इन्द्रस्य शत्रुर्भव वर्धस्व इत्यर्थे प्रतिपाद्ये अन्तोदात्तस्वरे प्रयोक्तव्ये आद्युदात्तः प्रयुक्तः अत्र ऋत्विजा अध्वर्युना। तेन आद्युदात्तस्वरेण अत्र बहुव्रीहि समासस्य यो अर्थः अभिप्रेतः सः अर्थः लब्धः। ऋत्विजा प्रयुक्तः यः आद्युदात्तस्वरः वर्तते सः इन्द्रशत्रुशब्दः, तेन तस्य बहुव्रीहित्वात् आद्युदात्तस्वरवतः शब्दस्य बहुव्रीहित्वात् वृत्रस्य इन्द्रः शातयिता जातः। तेन इन्द्रेण वृत्रस्य हननम् अभूत्। अत्र इन्द्रशत्रुवर्धस्व इति मन्त्रः ऊहितः इत्युक्तम्। तर्हि तत्र आद्युदात्तस्वरप्रयोगेन अस्य शब्दस्य बहुव्रीहि समासत्वात् इन्द्रः वृत्रस्य शातयिता सम्पन्नः इति कारणात् वृत्रस्यैव हननम् अभूत् अत्र इन्द्रेण। एवं सति अत्र इन्द्रशत्रुशब्दे यथा स्वरतः अपराधः जातः स्वरेण, तद्वारा स्वयं वृत्रः यथा नष्टः जातः, तद्वत् एतादृशस्वरेण वा वर्णेन वा अपशब्दप्रयोगेन अनभिमतार्थं च प्रतिपाद्य स एव वाक् अस्माकं कृते वज्रायुधस्सन् अस्मान् हिनस्ति इति तात्पर्यम्। अत्र इन्द्रशत्रुर्वर्धस्व इति मन्त्रः ऊहितः इत्युक्तम्। ऊहितस्य कथं मन्त्रत्वम् इति चेत् अत्र मन्त्रशब्दः बोधकपरः, अत एव भाष्ये च मंत्रो हीन स्वरतो इति प्रसिद्धमपि शिक्षापाठं परित्यज्य दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाः इत्येवं रीत्या
अत्र पंक्तिः भाष्यकारेण विरचिता। अतः अत्र मंत्रः इति शब्दस्य बोधकः इत्यर्थः भवति। एवञ्च अत्र दुष्टान् शब्दान् मा प्रयुङ्क्ष्महि, दुष्टशब्दप्रयोगेन अस्माकमेव स्वयं नाशः यथा न स्यात् तदर्थम् अध्येयं व्याकरणम् इत्युक्तम्। एवञ्च अत्र इदमेव तात्पर्यं। पुनः अत्रापि साक्षात् व्याकरणाध्ययनस्य प्रयोजनं नोक्तम्, अपितु तत्र अनभिमतार्थबोधकः सन् प्रत्यवायोत्पत्तौ अनिष्टं सिद्ध्यति इति तात्पर्यम्। अतः प्रत्यवायपरिहारः यथा स्यात् पापं यथा न स्यात् तदर्थमध्येयं व्याकरणम् इति तात्पर्यम्। इतः परं तृतीयं प्रयोजनम् अधिकृत्य प्रतिपाद्यते। तृतीयं प्रयोजनं तावत् यदधीतम्। अत्र भाष्यवचनं वर्तते, यदधीतम् अभिज्ञातं निगदेनैव शब्द्यते अनग्नावैव शुष्कैधः न तज्ज्वलति करहिचित् तस्मात् अनर्थकम् आधिगीष्महि इत्यध्येयं व्याकरणम् इत्युक्तम्। निन्दार्थवादोऽयं श्लोकः। श्लोकार्थस्य निरूपणं क्रियते अधुना। अर्थपरिज्ञानं विना यद्यद् अधीतं तत् निष्फलं भवति। अर्थात् अर्थबोधनं विना केवल पाठमात्रकरणं निष्फलं भवति। यथा शुष्कैधः अनग्नौ न ज्वलति निष्फलं भवति, तथा अर्थपरिज्ञानरहिताध्ययनं निष्फलम् इति भावः। अतः तेन किं निष्फलाध्ययनं भवतु इति चेत् निष्फलाध्ययनं निषिद्धं वर्तते। अत्र अधीतम् अभिज्ञातम् इति तावत् विरुद्धम्। इति चेत् अभिज्ञातम् इति शब्दस्य सुबादि संस्कारैः अभिज्ञातं, व्याकरणादि संस्कारैः अभिज्ञातम् इत्यर्थः ग्राह्यः। निगदेन इत्यस्य पाठमात्रेण इत्यर्थः। अनेन निन्दार्थवादेन निष्प्रयोजनाध्ययन अनौचित्येन निष्प्रयोजनं न अध्येयम् इति निषेधकल्पनम् अत्र क्रियते। अतः निषिद्धम् अध्ययनं मा भूत् इत्यध्येयं व्याकरणम् इत्यर्थः अत्र फलति। ततः परं चतुर्थं प्रयोजनं यस्तु प्रयुङ्क्ते इति। अत्र भाष्यवचनं वर्तते, यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोणन्तमाप्नोति जयं परत्र वाग्योगविद्दुष्यति चापशब्दैः। अनेन व्याकरणाध्ययनस्य अभ्युदय हेतुत्वं प्रदर्श्यते। अनेन वाक्येन अस्य श्लोकस्य अर्थं पश्यामः। यः कुशलः पुरुषः अधीतव्याकरणः वाग्योगवित् लक्षणस्मरणपूर्वकं सूत्रस्मरणपूर्वकं यथावत् अम्बूकृतादिदोषरहितान् शब्दान् व्यवहारकाले विशेषे अर्थविशेषे प्रयुङ्क्ते सः अनन्तं जयं परत्र आप्नोति, सः वाग्योगवित् अपशब्दैः दुष्यति च इत्यर्थः। वाचः योगः वाग्योगः। प्रकृतिप्रत्ययविभागपूर्वकम् अर्थविशेषपरत्वं वाग्योगः तद्वेत्ति इति वाग्योगवित्। अर्थात् प्रकृतिप्रत्ययविभागेन सह अर्थविशेषपरत्वं यस्य शब्दस्य सः वाग्योगः इत्युच्यते। तादृशवाग्योगं यः जानाति सः वाग्योगवित्। अर्थविशेषे यः प्रयुङ्क्ते इति कथनस्य अयमभिप्रायः, कश्चन शब्दः क्वचिदर्थे केनचित् निमित्तेन प्रयुक्तः साधुः, अन्यथा तु असाधुः। यथा अश्वे अश्वशब्दः जातिनिमित्तकः असाधुः, धनाभावनिमित्तकः साधुः। गवि गोनी शब्दः जातिनिमित्तकः असाधुः। एवं अर्थविशेषं सम्यक् परिज्ञाय युक्तं शब्दम् अर्थविशेषे यः प्रयुङ्क्ते सः जयमाप्नोति इत्यर्थः लभ्यते। एतावता श्लोकार्थः प्रतिपादितः। अत्र काचित् आशंका। अत्र वाग्योगविद् अपशब्दैः दुष्यति इत्युक्तं। दुष्यति नाम निन्द्यो भवति इति तात्पर्यं। कः? यः वाग्योगवित् सः निन्द्यः। किमर्थम्? अपशब्दज्ञानात् इत्युक्तं। वाग्योगवित् अपशब्दैः दुष्यति। तत्र श्लोके दुष्यति चापशब्दैः इत्युक्तं। कः दुष्यति इति संशये जाते तस्य समाधानम् उच्यते वाग्योगविदेव दुष्यति इति। किमर्थं वाग्योगविद् दुष्यति? सः वाग्योगवित्तु सूत्रस्मरणपूर्वकं शब्दान् तु अर्थविशेषे प्रयुङ्क्ते। एवं सति किमर्थं सः वाग्योगविद् दुष्यति इति प्रश्नः जायते अस्माकं मनसि। तस्य समाधानमुक्तं, यो हि शब्दान् जानाति अपशब्दान्नप्यसौ जानाति। यथैव हि शब्दज्ञाने धर्मः एवं अपशब्दज्ञानेऽप्यधर्मः। अथवा भूयानधर्मः प्राप्नोति। भूयांसोः अपशब्दाः अल्पीयांसः शब्दाः इति। इदानीं कश्चन पुरुषः साधुशब्दं जानाति, तर्हि गौः इति शब्दः साधुः इति ज्ञातश्चेत् गविबोधनाय, तर्हि गवि गोबोधनाय तद् अतिरिक्ताः शब्दाः यावन्तः सन्ति ते सर्वेपि अपशब्दाः इति ज्ञानं च तस्मै पुरुषाय जायते। एवं सति तस्य पुरुषस्य कृते साधुशब्दज्ञानं च वर्तते,
अपशब्दज्ञानं च वर्तते। एवं च अपशब्दज्ञानसत्त्वात् तस्मिन् पुरुषे सः निन्द्यो भवति इति कथनस्य तात्पर्यं। न केवलम् अपशब्दज्ञानेन केवलं पापं भवति, अपि तु भूयानधर्मः प्राप्नोति, पापाधिक्यं भवति इति कथ्यते। किमर्थं? भूयांसः अपशब्दाः, अल्पीयांसः शब्दाः, एकस्य शब्दस्य बहवः अपभ्रंशाः वर्तन्ते, एकैकस्य शब्दस्य बहवो अपभ्रंशाः। तद्यथा गौरित्यस्य गावी, गोणी, गोता, गोपोतलिका इत्येवमादयः बहवो अपभ्रंशाः वर्तन्ते। तर्हि एकः गौः इत्ययं शब्दः साधुः इति ज्ञाते सति तदतिरिक्ताः अन्ये सर्वेपि शब्दाः असाधवः गोबोधनाय प्रवृत्ताः। एवं सति तर्हि एकसाधुशब्दज्ञानेपि बहूनाम् अपशब्दज्ञानं तस्मै पुरुषाय वर्तते। अतः तस्मै पापाधिक्यं भवति, भूयानधर्मः प्राप्नोति इति कथितम्। अतः सः वाग्योगविद् दुष्यति अपशब्दैः इत्यर्थः लब्धः अत्र। यदि शब्दाः बहवः स्युः, अपशब्दाः अल्पीयांसः, तदेव अत्र विश्लेषतया प्रतिपाद्यते। अत्र प्रश्नः समुत्पद्यते, साधुशब्दज्ञानस्य धर्मजनकत्वं शास्त्रेण उक्ता वर्तते, परन्तु असाधुशब्दज्ञानस्य अधर्मजनकता तु शास्त्रेण नोक्ता। एवं सति अपशब्दज्ञाने कथम् अधर्मः प्राप्नुयात् इति प्रश्नः जायते। यथा एकः शब्दः सम्यक् ज्ञातः सुष्ठुप्रयुक्ते स्वर्गे लोके कामदुग्भवति इति श्रुतिवाक्यं। तर्हि साधुशब्दज्ञाने धर्मो भवति इत्येतावान् अर्थः अस्मात् श्रुतिवाक्यात् लभ्यते। अपशब्दज्ञानेन अधर्मः भवति इति तु वाक्यं न कथयति। तर्हि अपशब्दज्ञानेन अधर्मः प्राप्नोति सः पुरुषः यः वाग्योगविद् इत्ययमर्थः कथं वर्ण्यते इति प्रश्नः। अपशब्दज्ञानस्य अधर्मसाधनत्वम् अत्र अनुमानेन साध्यते। तद्धि अनुमानम् अपशब्दज्ञानम् अधर्मसाधनं धर्महेतु साधुशब्दज्ञान विरोधित्वात् यद् यद्विरोधि तत्तद् विरोधि फलजनकं यथा श्लैष्मिकद्रव्यसेवनम् इति। अर्थात् साधुशब्दस्य विरोधी कः? अपशब्दः। तर्हि साधुशब्देन धर्मरूपफलं जायते चेत् तद्विरोध्य अपशब्देन तद्विरुद्धं फलं जायते। अतः अपशब्दज्ञानेन अधर्मप्राप्तिर्भवति इति कथितम्। अपशब्दज्ञानम् अधर्मसाधनं, धर्मस्य हेतुभूतः यः साधुशब्दः, साधुशब्दज्ञानं धर्महेतोः कारणं किं? साधुशब्दज्ञानं। तद्विरोधित्वात् साधुशब्दज्ञान विरोधिकः अपशब्दज्ञानम्। अतः साधुशब्दज्ञानेन धर्मस्य आविर्भवश्चेत् तर्हि असाधुशब्दज्ञानेन अपशब्दज्ञानेन तद्विरोधि फलमपि जायते, अधर्मोऽपि जायते इत्यनुमीयते। कस्यचित् पुरुषस्य श्लेष्मरोगः वर्तते, तर्हि श्लैष्मिकद्रव्यसेवनेन, औषधिसेवनेन श्लेष्मरोगः वार्यते। तद्वदेव अपशब्दज्ञानेन साधुशब्दज्ञानविरोधिफलं यद्वर्तते धर्मः अधर्मः तदत्र अपशब्दज्ञानेन भवति इत्युक्तम्। अतः सः वाग्योगविदेव दुष्यति इति कथनं सङ्गच्छते इत्युक्तम्। ततः परं तर्हि यस्तावत् अवाग्योगविद् वर्तते तस्य का गतिः? वाग्योगविद् अपि निन्द्यो भवति, अधर्मभाग् भवति, तर्हि अवाग्योगविदः का गतिः? यदि शब्दाः बहवः स्युः, अपशब्दाः अल्पीयांसः, तदा तु यज्ञादेः पापजनकत्वेपि अधिकधर्मजनकत्वात् यज्ञेषु कस्यचित् पुरुषस्य यथा प्रवृत्तिः भवति तथा शास्त्रस्य अधिकधर्मजनकत्वेन ईषत्पापजनकत्वेपि शास्त्रे प्रवृत्तिः भवितुमर्हति। परन्तु अपशब्दानां भूयस्त्वात् आधिक्यात् शास्त्रस्य अधर्महेतुतया तत्र प्रवृत्तिः न स्यात्। अतः वाग्योगविदेव दुष्यति इत्येव वक्तव्यम् इत्याशयः। अवाग्योगविदः का गतिः इति मत्वा अत्र प्रश्नः जायते। अथ यो अवाग्योगवित् अज्ञानं तस्य शरणम् इत्युक्तं। सः तावत् अज्ञानी वर्तते, अतः न सः पापभाग् भवति न वा पुण्यभाग् भवति। यस्तावत् अवाग्योगवित् सः तावत् न पापभाग् नापि पुण्यभाक्। तर्हि पुनः तत्र आक्षेपः कृतः, एतत्तु विषमोपन्यासः इत्युक्तं। तस्य भादकं भाष्यवचनं तु विषमः उपन्यासः, न अत्यन्ताय अज्ञानं शरणं भवितुमर्हति, अत्यन्तमज्ञानं शरणं भवितुं नार्हति। उदाहरणं ददात्यत्र भाष्यकारः, यो हि जानन् वै ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि मन्ये पतितः स्यात् इति। अत्यन्ताय इति अव्ययम् अत्यन्तार्थे तिरश्चाम् अत्यन्तायोग्यत्वात्। अस्तु अज्ञानं शरणं मनुष्याणां तु योग्यत्वात् तैः निषिद्धानुष्ठानवर्जनार्थम् अवश्यं शास्त्रं विज्ञेयमेव। इदानीम् अज्ञानेन दोषे कृतेपि न अधर्मभाक्त्वं तस्मिन् जायते इत्युक्तं। तत्र किमुच्यते? अत्यन्तम् अज्ञानं
अधर्मभाक्त्वकारणं न इत्युक्तं। यतः तिरश्चां पशूनां कृते तादृश ज्ञानवाप्तियोग्यत्वं नास्ति, अतः तेषां कृते अत्यन्तम् अज्ञानं पापभाक्त्वं प्रति कारणं न स्यात् नाम। परन्तु मनुष्याः तावत् ये वर्तन्ते तेषां तत्र विवेकस्य सत्वात्, विवेकबुद्धेः सत्वात्, तेषां ज्ञानवाप्तेः योग्यतायाश्च सत्वात् तैः मनुष्यैः निषिद्ध अनुष्ठानवर्जनार्थं यद् निषिद्धं तस्य अनुष्ठानस्य वर्जनार्थं, निषिद्धस्य अनुष्ठानं यथा न स्यात् तदर्थम् अवश्यं कश्चन यत्नः कर्तव्यः, अवश्यं शास्त्रस्य अध्ययनं कर्तव्यम्। अतः अवाग्योगविदः एव महान् अनर्थः इति भावः। अत्यन्ताय इत्यनेन पदेन शास्त्र अज्ञानं नैव शरणम् इति कथनेन किञ्चिदज्ञानं शरणम् इति फलितम्। अर्थात् तात्पर्यं किं, किञ्चिदज्ञानं वर्तते तदानीं तत्र अधर्मभाक्त्वं न स्यात् नाम। कश्चन पुरुषः एकं ब्राह्मणं हन्ति, सः इत्थं न जानाति सः ब्राह्मणः इति, तदानीं तावत् ब्राह्मणः इति ज्ञानाभावेन अयं ब्राह्मणः इति ज्ञानं नासीत्, अतः ब्राह्मणहननप्रयुक्तपापभाक्त्वम् अस्मै न भवति। यदि अयं ब्राह्मणः इति ज्ञात्वा यदि हन्ति तदानीं तावत् तत्प्रयुक्तपापभाक्त्वम् अस्मै अवश्यं प्रवर्तते एव। अस्मै अवश्यं पापभाक्त्वं ब्राह्मणहननप्रयुक्तपापभाक्त्वम् अस्मिन् पुरुषे जायते एव इति तात्पर्यम्। अर्थात् ब्राह्मणवध्यादेः पापजनकत्वेपि वध्यादेः ब्राह्मणत्वेन अज्ञानमेव पापाल्पत्वे प्रयोजकम् इति लभ्यते। अर्थात् अल्पं पापं लभ्यते कदा अयं यः वर्तते पुरुषः पुरोवर्ती सः ब्राह्मणः इति ज्ञानाभावे तदानीं हतवान् कश्चन पुरुषः तं ब्राह्मणं, तदानीं तावत् सः अल्पपापभाग् भवति। यदि अयं ब्राह्मणः इति ज्ञात्वा हन्ति तदानीं सर्वात्मना सः पापभाग् भवत्येव इति तात्पर्यम्। एवं च निषेधशास्त्रम् अजानन् ब्राह्मणत्वादिज्ञानपूर्वकं तद्वधादि यः कुर्यात् सोऽपि पतित एव। अर्थात् ब्राह्मणः इति जानाति परन्तु ब्राह्मणो न हन्तव्यः इति शास्त्रं न जानाति, एवं सति यः तावत् ब्राह्मणं हन्ति तदानीं तावत् सः अवश्यं पापभाग् भवत्येव। यतः तेन मनुष्येन अवश्यं किञ्चित् शास्त्रं ज्ञातव्यं वर्तते, सः पशुवत् नास्ति, अयं तु मनुष्यः बुद्धिमान् वर्तते, अतः तया विवेकबुद्ध्या अनेन किञ्चित् ज्ञानमर्जनीयम् आसीत्। परन्तु स्वजीवने तादृशप्रवृत्तेः परित्यागेन सः ब्राह्मणं हन्ति, ब्राह्मणः ब्राह्मणमिति ज्ञात्वा हन्ति, ब्राह्मणो न हन्तव्यः इति शास्त्रं न जानाति, एवमपि सः पापभाग् भवत्येव। अतः अपशब्दैः कः दुष्यति इति प्रश्ने अवाग्योगविदेव दुष्यति। अतः यः वाग्योगविद् विज्ञानं तस्य शरणं, तर्हि अपशब्दज्ञानात् अधर्मः प्राप्नोति तस्मै वाग्योगविदे इति यदुक्तं तत्तु अपशब्दप्रयोगे एव अधर्मः, न तु तज्ज्ञाने इति न दोषः इति भावः। अर्थात् यस्तावद् वाग्योगविद् वर्तते यदि सः अपशब्दं प्रयुङ्क्ते तदानीमेव सः पापभाग् भवति, न तु केवल अपशब्दज्ञानेनैव। अतः अपशब्दज्ञानमात्रेण पापभाग्त्वं नास्ति, अपशब्दप्रयोगेनैव सः पापभाग् भवति इति तात्पर्यम्। पुनरत्र भाष्ये प्रश्नः कृतः क्व पुनरिदं पठितम्, अयं श्लोकः कुत्र पठितः इति। तर्हि भाष्यकारेण समाहितं भ्राजा नाम श्लोकाः इति। पुनरत्र प्रश्नः कृतः किं च भोः श्लोकाः अपि प्रमाणं, किं श्लोकाः अपि प्रमाणं भवितुमर्हन्ति वा? तत्र प्रश्नः कृतः पूर्वमेव मया उक्तं गते पाठे। भाष्यपङ्क्तीनाम् इयं शैली वर्तते, वादिप्रतिवाद्योः संवाद इव भाष्यपङ्क्तेः रचनं वर्तते। तर्हि अत्र प्रतिवादिना पृष्ठे क्व पुनरिदं पठितं भाष्यकारेण समाहितं भ्राजा नाम श्लोकाः, तत्र पुनः प्रतिवादी पृच्छति श्लोकापि प्रमाणं भवितुमर्हन्ति वा? तर्हि भाष्यकारेण पुनः प्रश्नः कृतः किं चातः, तेन किं श्लोकाः प्रमाणं भवितुं नार्हन्ति वा, किं चातः? यदि प्रमाणम् अयमपि प्रमाणं भवितुमर्हति इति पुनः प्रतिवादी कथयति। यदुदुम्बरवर्णानां घटीनां मण्डलं महत् पीतं न गमयेत् स्वर्गं किं तत् क्रतुगतं नयेत् इति। उदुम्बरवर्णानां सुरापानं क्रियते, यदि तत् सुरापानं स्वर्गं गमयितुं न प्रभवति तर्हि क्रतुगतं सुरापानं कथं क्रतुं नयेत् इति परिहासरूपेण कश्चन श्लोकः वर्तते। तत्र समाधानमुक्तं भाष्यकरेण प्रमत्तगीश एषः अत्र भवतः, यस्तु अप्रमत्तगीतः तत् प्रमाणम् इति। एवं च पूर्वोक्तश्लोकः अत्र अप्रमत्तगीतः, अत्र आप्तेन उक्तः, आप्तवाक्यं भवति तत्। इदं तु केनचित् प्रमादेन केनचित् पुरुषेण प्रयुक्तो वर्तते सुरां पीत्वा, अतः सः आप्तः नास्ति, आप्तवाक्यं नास्ति तत्।
यद् उदुम्बरवर्णानां घटीनां मण्डलं महत् पीतं न गमयेत् स्वर्गं किं तत् क्रतुगतं नयेत् इतीदं पद्यं न आप्तप्रयुक्तं यस्तु प्रयुक्ते कुशलो विशेषे शब्दान् यथावद् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगविद्दुष्यति चापशब्दैः इति पद्यं तु आप्तप्रयुक्तं वर्तते। अतः तस्य प्रमाणत्वं भवितुमर्हति इत्येवं अत्र चतुर्थं प्रयोजनं निरूपितम्। अत्रापि पूर्वोक्तवत् साक्षात् प्रयोजनं नाभिहितं, प्रत्यवायपरिहाररूपेण प्रत्यवायपरिहारः अत्र फलत्वेन उपात्तम्, अतः व्याकरणाध्ययनं कर्तव्यमिति प्रेरणा लभ्यते अस्मात्। अतः पंचमं प्रयोजनम् अत्र उच्यते अविद्वांसः। अत्र भाष्यवचनं तु अविद्वांसः प्रत्यविवादे नाम्नो येन प्लुतिं विदुः कामं तेषु विप्रोष्य स्त्रीष्विव अयमहं वदेत स्त्रीवन्मा भूम इत्यध्येयं व्याकरणम्। यः अविद्वान् प्रत्यविवादवाक्ये टेः प्लुतं कर्तुं न जानाति तेषु कामं नाम निश्शङ्कम् इत्यर्थः अयम् अहम् इति वदेत्, न तु अभिवादये देवदत्तोऽहम् इत्यादिना संस्कृतेन वाक्येन इत्यर्थः। तेन स्त्रीषु एव अयमहम् इति अभिवादनं कर्तव्यं। तत्र नाम्नः गोत्रस्य वा उच्चारणम् अनावश्यकं। यथा स्त्रीषु नामोल्लेखं वा उत गोत्रोल्लेखो वा नास्ति, तथैव यः विद्वान् प्लुतं न विदधाति प्रत्यभिवादवाक्ये टेः प्लुतं न करोति तस्मै तावत् स्त्रीषु इव अयमहमिति वक्तुं शक्यते, अभिवादनं कर्तुं शक्यते। प्रत्यभिवादवाक्यं नाम अभिवादनोत्तरम् आशीर्वचनार्थं यद्वाक्यम् उच्यते तत् प्रत्यभिवादवाक्यम् इत्युच्यते। एवं च तद्वत्करणेन सूचितशास्त्रज्ञानित्वकृत अपमानप्रयुक्त दुःखभाजौ मा भूम इत्यध्येयं व्याकरणम्। अर्थात् अपमानभाक्त्वम् अस्मासु न स्यात् इत्येतदर्थं व्याकरणस्य अध्ययनं कार्यमित्युक्तम्। अथ षष्ठं प्रयोजनं विभक्तिं कुर्वन्ति। याज्ञिकाः पठन्ति प्रयाजा सविभक्तिका कार्याः न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुम् इति। प्रयाजानां सविभक्तिकया निर्देशार्थं व्याकरणस्य अध्ययनं कार्यम्। अत्र पुनः मीमांसायां यागानां विभागः कृतः प्रयाजयागः अनुयाजयागः इति। तर्हि प्रयाजाः सविभक्तिकाः कार्याः इति। अतः प्रयाजयागेषु सर्वेपि मंत्राः सविभक्तिकाः न निर्दिष्टाः। पुनः तत्र तत्र पञ्चप्रयाजाः सन्ति। एतेषु पञ्चसु अपि प्रयाजेषु भिन्न भिन्न विभक्तीनां प्रयोगः कर्तव्यः वर्तते। तर्हि तदनुसारेण कस्मिन् यागे कस्मिन् प्रयाजे यागे का विभक्तिः प्रयोक्तव्या इत्येतदर्थं व्याकरणस्य अध्ययनम् अवश्यं कर्तव्यम् इत्युक्तम्। ततः परं सप्तमं प्रयोजनं यो वा इमां पदशः स्वरशो अक्षरशो वाचं विदधाति स आर्त्विजीनो भवति आर्त्विजीना स्याम इत्यध्येयं व्याकरणम्। यः इमां वाचं पदशः स्वरशः अक्षरशः वाचः प्रयोगं करोति स आर्त्विजीनो भवति। आर्त्विजीनो नाम ऋत्विजम् अर्हति। यः यज्ञऋत्विग्भ्यां तत्कर्म अर्हति इति यज्ञऋत्विग्भ्यां घकयौ इति सूत्रेण यज्ञऋत्विग् शब्दाभ्यां तत्कर्म अर्हति इत्यर्थे घकैं प्रत्ययो विधीयेते। ते आर्त्विजीनो नाम ऋत्विक्त्वम् अर्हति अयम्। आर्त्विजीनाः स्याम ऋत्विक्त्वम् अस्मासु यथा स्यात् तदर्थं च व्याकरणम् अध्येयम्। यतः पदशः अक्षरशः स्वरशः च यदा वयं शुद्धान् शब्दान् यदा वयं वदामः तदानीमपि वयम् आर्त्विजीनाः भवामः। अर्थात् ऋत्विक्त्वम् अस्मासु यथा स्यात् तद्योग्यता अस्मासु यथा स्यात् तदर्थम् अत्र व्याकरणस्य अध्ययनं कर्तव्यमिति तात्पर्यम्। एवं च इतोपि 6 प्रयोजनानि वर्तन्ते। एतेषाम् आनुषङ्गिकप्रयोजनानाम् अवशेषभागः अपरे पाठे अत्र निरूप्यते। धन्यवादः।